ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपाय कदा मह्यं ददान्ति स्वपदान्तिकम्। नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमति भक्ति वेदांत स्वामिन् इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। श्री विष्णुर्वाच प्रारब्धं भुज्यमानो हि गीताभ्यासारता सदा समुक्ता स सुखी लोके कर्मणानुपलिप्यते। महापापादिपापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति नलिनीदलमम्बुवत्। गीताया पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै। सर्वे देवाश्च ऋषयो योगिनः पानगश्च ये गोपाला गोपिका वापि नारदोद्धव पार्षदये। सहायो जायते शीघ्रं यत्र गीता प्रवर्तते यत्र गीता विचाराश्च पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वी निवसामि सदैव हि। गीताश्रयेऽहं तिष्ठामि गीता मे चोत्तमं गृहम्। गीता ज्ञानमुपाश्रित्य त्रिलोकान् पालयाम्यहम्। गीता मे परमा विद्या ब्रह्मरूपा न संशया अर्धमात्राक्षरा नित्या स्वानिर्वाच्या पदात्मिका। चिदानन्देन कृष्णेन प्रोक्तस्वामुखतोऽर्जुन वेदत्रयीपरानन्दात् तत्त्वार्थज्ञानसंयुता याष्टादशा जपे नित्यं नरो निश्चलमानसा ज्ञानसिद्धिं सलभते ततो याति परं पदम्। पाठे असमर्थसम्पूर्णं ततोर्धं पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः। त्रिभागं पठमानस्तु गंगास्नानं फलं लभेत् षडंशं जपमानस्तु सोमयागफलं लभेत्। एकाध्यायं तु यो नित्यं पठते भक्तिसंयुता रुद्रलोकं न वाप्नोति गणो भूत्वा वसेच्चिरम्। अध्यायं श्लोकपादं वा नित्यं या पठति नरः स याति नरकां यावन्मन्वन्तरं वसुन्धरे। गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौत्रिणीकं तथार्धं वा श्लोकानां या पठे नरः चन्द्रलोकमवाप्नोति वर्षाणामायुतं ध्रुवम्। गीता पाठा समायुक्तो मृतो मानुषतां व्रजेत्। गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम्। गीतेत्युच्चार संयुक्तो म्रियमाणो गतिं लभेत्। गीतार्थाश्रवणासक्तो महापापायुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते। गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशा जीवन्मुक्ता स विज्ञेयो देहान्ते परमं पदम्। गीतामाश्रित्य बहवो भूभुजो जनकादया निर्धूता कल्मषालोके गीतायाता परं पदम्। एतन्महात्म्य संयुक्तं गीताभ्यासं करोति या
सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् गीताया पठनं कृत्वा महात्म्यं नैव या पठेत् वृथा पाठो भवेत् तस्य श्रम एव युदाहृता। हरे कृष्ण। Hare Krishna. Is it visible? Yes. Okay. Hare Krishna. Shattila Ekadashi. Hare Krishna. So, what is the significance of this Ekadashi? Every Ekadashi has its significance. Every Ekadashi has its importance. Shattila Ekadashi is also known as Krishna Ekadashi, Tilda Ekadashi. Shattila Ekadashi has a great religious and spiritual significance among Hindus. It is believed that the devotees who donate sesame seeds, means till, on the sacred day of Shattila Ekadashi get salvation and directly go to Vaikuntha. It is also known as Krishna Ekadashi. It is believed that people should offer till to their forefathers and the ancestors. So every Ekadashi has its story. So as per the legend, the Hindu scripture, there was a lady who had immense wealth. I mean, she was been belonging from a very aristocratic family. She used to donate a lot to poor people and usually perform huge charities to the needy. She used to distribute valuable products, clothes, and a lot of money to them, but never donate food to the poor. It is believed that among all the donations and charities, the most significant and divine of the donation of food is to offer great marriage to the one who performs donations. By seeing this, Lord Krishna decided to make the lady aware of this fact. He appeared in a form of beggar in front of the lady and asked for the food. As expected, she denied giving food and donations and drove him away. The beggar kept on asking for food and food again. As a result, that the lady insulted Lord Krishna, who was in a form of beggar, and in anger put a clay ball in the begging bowl instead of giving food. Seeing this, he thanked the lady and left the place. When the lady returned back to her home, she was surprised by observing that all the food which was there in her house was converted into clay. All the food that was there in their house, all the food that was being converted into clay. Even whatever she purchased also turned into clay only. Her health started deteriorating due to hunger. She prayed to the deity to save her from all this. Listening to the request to the lady, Lord Krishna appeared in her dreams and reminded her of the day when she drove away the beggar and the way she insulted him by throwing the clay ball instead of food in his bowl. Lord Krishna made her understand that by doing such deeds, she invited her misfortune, and this is why all such circumstances are taking place. He advised her to donate food to the poor and needy on the day of Shatila Ekadashi, and also observe a strict fast of Shatila Ekadashi with complete devotion. The lady observed a fast as well as donated a lot of food to the needy and the poor. As a result, she gained back to her wealth, good health, and happiness in life. So, from this story, we learned that food donation is the most important. So, devotees are requested unmute themselves for chanting Hare Krishna Maha Mantra. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Rama Hare Rama Hare Hare, Hare Krishna, Krishna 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 Hare Hare Hare, Hare Rama, Hare Hare Rama Rama, Rama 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 Hare Rama, Hare Hare, Hare. Hare Krishna, Krishna Krishna Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare, Last time, please. Hare Krishna, Hare Krishna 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 Hare Hare, Krishna. Hare Rama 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 Hare Hare. Hare Krishna. So, what are the benefits of this Ekadashi? So, every Ekadashi has its significance, every Ekadashi has its story. So, every Ekadashi has a benefits. So, by observing the fast of this Ekadashi with complete devotion, and devotees get bestowed with abundance of wealth, good health, and prosperity in all their birth. By donating money, clothes, and food to the needy on the day of this Ekadashi, the devotees get a lot of merits
and they never run short of food or face loss of wealth and prosperity in their homes. So these are the most prominent benefits of this Ekadashi. Moving ahead, what to do on Ekadashi means what are the rituals that we need to follow on Ekadashi. First, the devotees first should wake up early in the morning, take a holy bath, wear nice clothes before commencing the rituals. It is important to have a firm devotion and dedication while performing puja. It is believed that without offering Tulsi Patra, puja is considered to be incomplete. Bhog Prasad must be sattvic, fruit, milk products, and fried potatoes. After distributing Bhog Prasad, devotee can break their fast by having sattvic meal. In the evening, people should light a diya in Tulsi plant. It is important to have a firm devotion and dedication while performing the puja. The devotee plays an idol of Lord Vishnu along with Sri Yantra, light a diya with desi ghee, offer flowers or garlands and sweets. So these are the rituals that we need to follow on Ekadashi. Make sure do not eat rice on the day. So now, what not to do on Ekadashi? Just now we have discussed what are the things or what are the rituals that we need to follow on Ekadashi. Now, what not to do on Ekadashi? So do not pluck tulsi leaf on the day of Ekadashi as it is considered to be inauspicious. Do not eat non-vegetarian food, onion, garlic, as the food comes under tasmic food items. Do not consume alcohol and cigarettes on this day. Do not speak ill to others. A very happy Ekadashi. Hare Krishna. Hare Krishna Mata. Hare Krishna. Hare Krishna. Yeah, who is sharing the screen? Shlokas. Hare Krishna Mataji. Yes, Mataji. Shramita Mataji. Hare Yes, Krishna. Mataji. Shall I start? Yes, Mataji. Go ahead. अथ प्रथमोऽध्यायः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किम् अकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यम् उपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्या महतीं च मूं व्यूढं द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुना समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथा अस्माकं तु विशिष्टाये तान्निपोधा द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्त्वा जीविताः नानाशस्त्रप्रहरणाः सर्वे युधा विशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्वयिदम् एतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागम् अवस्थिताः भीष्मम् एवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनाद्योच्चैः शङ्खं दद्मौ प्रतापवान् तथा शङ्काश्च भैर्यश्च पणवानका गोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् तथा श्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः
पञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषा मणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथ्वीं चैव तुमुलो भयनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदम् आह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थाप्य मे अच्युता यावद् एतान् निरीक्षेऽहं योद्धुकामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् अवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणा प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरून् इति तत्र पश्यत् स्थितान् पार्थः पितॄन् अथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वशूरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विषीदन् इदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं श्रंसते हस्तात् त्वक्चैव परिदाह्यते न च शक्नोमि अवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनम् आहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषाम् अर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्या पितरः पुत्रास्तथैव च पितामहाः मातुला श्वशुरा पौत्राः श्याला सम्बन्धिनस्तथा एतान् न हन्तुमिच्छामि ज्ञातोऽपि मधुसूदन अपि राज्यस्य हेतो किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापम् एवाश्रयेद् अस्मान् हत्वैतान् आततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबन्धवान् स्वजनं हि कथं हत्वा सुखिना श्याम माधव यद्यप्येतेन पश्यन्ति लोभपहत चेतसः कुलकस्य कृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयम् अस्माभिः पापात् अस्मान् निवर्तितुं कुलक्षया कृतं दोषं प्रपश्यब्धिर्जनार्दन
कुलक्षये प्रणश्यन्ति कुलधर्मा सनातना धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो ह्येषं लुप्तपिण्डोदकक्रिया देवर्षिभूताप्तनृणां पितॄणां न किङ्करो नार्य हरे कृष्ण देवर्षिभूताप्तनृणां पितॄणां न किङ्करो नायमृणी च राजन् सर्वात्मनाय शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तम् दोषैरेतैः कुलज्ञानं वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्मा कुलधर्माश्च शाश्वताः उत्सन्ना कुलधर्माणां मनुष्याणां जनार्दन नरकेत्यतं वासो भवतीत्यनुशुश्रुमा अहो बता महत्पापं कर्तुं व्यवसिता वयं यद्राज्या सुखलोभेन हन्तुं स्वजनम् उद्यताः यदि माम् अप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्था उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। अथ द्वितीयोऽध्यायः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलम् इदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यमास्मागमः पार्थानैतत्त्वयि उपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्मम् अहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा हरिसूदन गुरून् अहत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामांस्तु गुरून् इहैव भुञ्जीय भोगान् रुधिराप्रतिक्तान् न चैतद्विद्म कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यान् एव हत्वा न जीविषामस्तेव स्थिता प्रमुखे धार्तराष्ट्रा कार्पण्यदोषोपहता स्वभावा पृच्छामि त्वां धर्मसम्मूढचेता यच्छ्रेयशान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमाव असपत्नं वृद्धं राज्यं सुराणाम् अपि चाधिपत्यम्। सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः न योत्स्या इति गोविन्दम् उक्त्वा तूष्णीं बभूवः।
तम उवाच ऋषिकेशः प्रहसन् इव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञवादांश्च भाषसे गतासून् अगतासूंश्च नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैवा न भविष्यामः सर्वे वयम् अतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णा सुखदुःखदाः आगमापायिनो अनित्यास्तां तितिक्षस्व भारत। यं हि नावथयन्त्येते पुरुषं पुरुषर्षभा समदुःखा सुखं धीरं सोमृतत्वाय कल्पते। नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वन्योस्तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वम् इदं ततं विनाशम् अवयस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्ता इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्मात् युध्यस्व भारत। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन् नायं भूत्वा भवितवा न भूय अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं य एनम् अजमव्ययं कथं सा पुरुषः पार्था कं घातयति हन्तिकम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। अच्छेद्योऽयम् अधायोऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुरचलोऽयं सनातनः। अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि। जातस्य हि ध्रुवोर्मृत्युर्ध्रुवं जन्मामृतस्य च तस्मात् अपरिहार्येथे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवना। आश्चर्यवात् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्मम् अपि चावेक्ष्य न विकम्पितुमर्हसि। धर्म्याधियुद्धात् श्रेयो अन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रिया पार्थे लभन्ते युद्धमीदृशम्। अथ चेत्त्वम् इमं धर्म्यं संग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते वयं सम्भावितस्य च कीर्तिर्मरणात् अतिरिच्यते। भयाद्रणात् उपरतं
मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्य वादांश्च बहून् विदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्रपश्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एषा ते विविता सांख्ये बुद्धिर्योगे त्व इमां शृणु बुद्धया युक्तो यया पार्थ कर्म बन्धनं प्रहास्यसि नेहाभिकर्मनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पम् अप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखाह्यनन्ताश्च बुद्धयो व्यवसायिनाम् याम् इमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादारथा पार्था नान्यत् अस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्या गतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्या विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावान् अर्थ उदापाने सर्वथा सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्याभिजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मा फलहेतुर्भूर्मा ते सङ्गोत्स्व अकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणफलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धा विनिर्मुक्ता पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रुतस्य च श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधाव अचला बुद्धिस्तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधि किं प्रभाषेत किम् आसीत् व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थामनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागाभयक्रोधाः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्याशुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मो नाग्निव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वाशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो अभिजायते
क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषा विमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्ना चेतसो ह्यासु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयत शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावम् इवाम्भसि तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानम् अचला प्रतिष्ठं समुद्रमापा प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति एष ब्राह्मी स्थिति पार्था नैनं प्राप्य विमुह्यति स्थितिवास्यम् अन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः हरे कृष्णा कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे हरे। हरे कृष्ण माताजी। हरे कृष्ण दीक्षित। हरे कृष्ण। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ज्ञायसि चेत् कर्मणस्ते मदा बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तत् एकं वद निश्चित्य येन श्रेयोऽहम् आप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोष्णते न च संन्यसनात् एव सिद्धिं स्मृति गच्छति न हि कश्चित् क्षणम् अपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवश्कर्म सर्वप्रकृतिर्जैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचार स उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगमसक्तः स विशिष्यते नयतं गुरुकर्मत्वं कर्मजो यो ह्यकर्मणां शरीरयात्राभिचते न प्रसिद्ध्येत् अकर्मणां यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धन तत् अर्थं कर्म कौन्तेय मुक्तसङ्गः समासर सह यज्ञा प्रजा सृष्ट्वा पुरोवास प्रजापति अनेन प्रसविष्यत्वम् एष वो सत्विष्टकामधुक् देवान् पावयतानेन ते देवा पावयन्तु वा परस्परं पावयन्त श्रेम परम् अवाप्स्यते इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञपाविता तैर्दत्तान् न प्रधास्यैभ्यो यो भुङ्गतेस्तेन एव स यज्ञशिष्टाशिना सन्तो मुच्यन्ते सर्वकिल्पिषै पुञ्जयते ते त्वखं भावा ये पश्यन्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् न सम्भव यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भव कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म
नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति यः अखायुरिन्तर्यारामो मोहं पार्थ स जीवति यस्त्वात्मा रतिरेव स्यात् आत्मतृप्तश्च मानवा आत्मन्येव च हन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्तो नाकुते नेह कश्चन न चास्य सर्वभूतेषु कश्चित् अर्थव्यपाश्रय तस्मात् असक्तः सततं कार्यं कर्म समासर असक्तो ह्याचरन् कर्म परम् आप्नोति पुरुष कर्मणैव हि संसिद्धिम् आस्थिता जना खादय लोकसङ्करहम् एवापि सम्पश्यन् कर्तुम् अर्हसि यत् आचरति श्रेष्ठस्तत्तत् एवेतरो जन स यत् प्रमाणं गुरुते लोकस्तत् अनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यति ह्यहं न वर्तेयं जातु कर्मण्यदन्त्रितः मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेतहं शङ्करस्य च कर्तास्यम् उपहन्यामि मा प्रजां सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वांस्तथा सक्ताः शिखीर्षोर्लोकसङ्करं न बुद्धिभेदं जनयत् अज्ञानं कर्म संकीनां जोषयेत् सर्वकर्माणि विद्वान् युक्त समासरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहम् इति मन्यते तत्त्वा वित्तु महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढा संचयते गुणकर्मस तान् कृत्स्नान् विधो मन्थान् कृत्स्नविन्न विशालतत् मयि सर्वाणि कर्माणि सन्न्यस्यात्यात्मचेतसा निराशीर्निर्ममो भूत्वा युत्यस्व विगतज्वरम् ये मे मतं मितं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो न सूयन्तो मुच्यन्ते ते अपि कर्मभिः ये त्वेतत् अप्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढां तान् वित्ति नष्टान् चेतसा सदृशं चेष्टते स्वस्या प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशम् आगच्छते तौ ह्यस्य प्रपन्थिनौ श्रेयान् स्वधर्मो विगुण परधर्मात् स्वनुष्ठितात् स्वे धर्मनितनं श्रेय परधर्मो भयावह अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरति पुरुष अनिच्छन्नन् अपि वाश्रेण बलातिव नियोजितः श्रीभगवानुवाच कामैष क्रोधैष रजोगुणसमुद्भव महाशनो महापाप्मा वित्तयेनम् इह वैरिणं धूमेनाव्रियते व्यग्निर्यथा तर्ष्णो मलेसनः यथोल्पेनावृतो कर्पस्तथा तेनेतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिर् अस्यातिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्मात् त्वम् इन्द्रियाण्यादौ नियम्ब परदर्शभ पाप्मानं प्रजहिह्येनां ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मम मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तथा
एवं बुद्धे परं भूत्वा समस्तत्यात्मानमात्मनः जयि शत्रुं महाबाहो कामरूपं दुरासदम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। Hare Krishna Mataji. Rachayita Mataji, yes. Hare Krishna. Can you see my screen? Can you? Okay. Srimad Bhagavad Gita, chapter 4, Atha Chaturtho Adhyaya. Shri Bhagavan Vacha Imam Vivashyate Yogam Proktvan Aham Avyayam Vivasvan Manave Praha Manu Ekash Kave Abhavi Evam Parampara Praptam Imam Rajasayo Vidhu Sakale Neha Mahata Yogo Nashta Parantapa सा एवं मया तेभ्यः योगं प्रोक्ता परन्तरा भक्तोऽसि मे सखा चेति रहस्यं हि एतदुत्तमम्। अर्जुनवाच अपरं भवतो जन्म परं जन्म विवस्वत कथमेतत् विजानीयं त्वम् अदौ प्रोक्तवान् इति। श्री भगवान् वाच बहुनि मे व्यतीतानि जन्मानि तवार्जुन तानि अहं वेद सर्वाणि न त्वं वेत्था परन्तप अजोऽपि सन् अव्ययात्मा भूतानाम् ईश्वरोऽपि सन् प्रकृतिं स्वम् अधिष्ठाय सम्भवामि आत्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेद तत्त्वता त्यक्त्वा देहं पुनर्जन्म नेति मम इति सोऽर्जुन। वितरागा भया क्रोधा मन्मया मम उपाश्रिता भवो ज्ञाना तापसा पुता मद्भवमगता ये यथा मम प्रपद्यन्ते तं तथैव भजामहम्। मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वसा काङ्क्षन्ता कर्मणां सिद्धिं यजन्ता इह देवता। क्षिप्रं हि मनुष्ये लोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मया शस्तं पुनः कर्म विभागश तस्य कर्तारम् अपीमं विधि अकृतरम् अव्ययम्। नामं कर्माणि लिम्पन्ति नामे कर्म फले स्वर इति मां यो अभिजान्ति कर्माभिना सबध्यते। एवं ज्ञानात् कर्तं कर्म पूर्वे अपि मुमुक्षुभिः कुरु कर्मैव तस्मत्त्वं पूर्वतरं कृतं किं कर्म किम कर्मेति काव्यो अपि अत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यज्ञानात् मोक्षये शुभः। कर्मो हि अपि बोधाव्यं च विकर्मणा अकर्म च बोधाव्यं गहना कर्मणो गति। कर्माणि अकर्माया पश्ये अकर्माणि च कर्मया सा बुद्धिमान् मनुष्येषु सा युक्ता कृष्ण कर्मकृत् यस्य सर्वसमारम्भा कामसङ्कल्प वरीचिता ज्ञानाग्निदग्ध कर्माणं तम् आहु पंडितं बुधा त्यक्त्वा कर्मफलं संगं नित्यतृप्तो निराश्रय कर्माणि अविप्रवृत्तोऽपि नैव किञ्चित् करोति स नियसे यदा चिदात्मा त्यक्त्वा सर्वपरिग्रह शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टो
द्वन्द्वातीतो विमात्सरा समासिद्धो असिद्धोश्च कृत्वा पीना निबध्यते अगतसङ्गस्य मुक्तस्य ज्ञानावशिष्टचेतसा यज्ञस्याचरत कर्मा सङ्गं प्रवलीयति ब्रह्मापानं ब्रह्माग्नो ब्राह्मणाहुतं ब्रह्मैवातेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिना पर्युपासते ब्रह्माग्नवापरे यज्ञं यज्ञैवो पजुवति श्रोत्रादि इंद्रियाणि अन्ये संयम याग्नुसुजुवति शब्दादिन विषयान्य इंद्रियाग्नुसुजुवति सर्वेन्द्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नो जुह्वति ज्ञानदीपते द्रव्ययज्ञा तपोयज्ञा योगयज्ञा तथा परे स्वध्यया ज्ञानयज्ञश्च यथा संसितावृता अपाने जुह्वति प्राणं प्राणे अपानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणा अपारे नियता हरा प्राणान् प्राणेषु जुह्वति सर्वेऽपि एते यज्ञविदो यज्ञाशापितकल्मषा यज्ञासिस्तामृता भुजो यन्ति ब्रह्म सनातनं नायं लोकोऽस्ति अयज्ञस्य कुतोऽन्यः कुसत्तमा एवं बहुविधा यज्ञा विधाता ब्राह्मणो मुखे कर्मजन्वेदितं सर्वन् एवं ज्ञानात् विमुक्षसे चेयन्त्रव्यमयज्ञात् ज्ञानाय ज्ञानपरन्तपा सर्वं कर्मखिलं पाठ ज्ञानपरिसमाप्यते तद्विधि प्राणिपातेन परिप्रश्नेन सेवय उपादिक्ष्यन्ति ते ज्ञानं ज्ञानिना तत्त्वदर्शिना यज्ज्ञानात्मना पुनर्मोहम् एवं यशासि पाण्डव येन भूतानि अशेषानि द्रक्ष्यासि आत्मनि अथो मयि अपि चेदसि पापेभ्यः सर्वभ्यः पापकृत्तमा सर्वं ज्ञानफलेनैव वृजिनं सन्तरिष्यसि यथैधांसि समसमि भस्मसत्कुरुतेऽर्जुन ज्ञानाग्ना सर्वकर्माणि भस्मसत्कुरुते तथा नहि ज्ञानेन सदृशं पवित्रं हि विद्यते तत् स्वयं योगसंसिद्धा कालेनात्मानि विन्दति श्रद्धा वै लाभते ज्ञानं तत्परसंयतेन्द्रिय ज्ञानं लब्ध्वा परं सन्तिम् आचारेणाधिगच्छति अज्ञानाच्च श्रद्धानश्च संसस्यात्मा विनाशति नायं लोकास्ति नापारो न सुखं संशयात्मना योगसन्न्यस्तकर्माणं ज्ञानं सञ्चीन संशयम् आत्मावन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मना छित्त्वैतं संशयं योगम् अधस्थोऽस्थित भारत इति श्रीमहाभारते शतसहस्रसंहितायां व्ययशिक्षायां भीष्मपर्वणि श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्म संन्यासयोगो नाम चतुर्थोऽध्याय हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा।
Just a minute, I'll do some work. अथ पंचमोऽध्याय अर्जुनवाच संन्यासं कर्मणं कृष्ण पुनः योगं च संससि यश्रेया एतयो एकं तन्मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच संन्यास कर्मयोगश्च निश्रेयश्च करफुभो तायोस्तु कर्म संसाय कर्मयोगो विशिष्यते ज्ञानेन स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं भण्डत् प्रमुच्यते साङ्ख्ययोगो पृथक् बाल वदान्ति न पण्डित एकमे अपि अस्थित सम्यक् उभयो विन्दते फलम् यत्सङ्खाय प्रप्यते स्थानं तद्योगेऽपि गम्यते एकं संख्यं यच्च योगं च या पश्याति तपश्यति संन्यासः तु महाबाहो दुःखमाप्तुम् अयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रिय सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यति नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्वतः पश्यन् सर्वन् स्पर्शन् जघ्रन् अश्यन् गच्छन् स्वपन् श्वसन् प्रालपन् विसृजन् गृह्णन् अन्विषन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मणि अर्धय कर्माणि सङ्गं त्यक्त्वा करोति य लिप्यते न स पापेन पद्मपत्रम् इवां वशा कायेन मानसा बुद्धया केवले इन्द्रिये अपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तकर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकम् अयुक्ता कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मानसा संन्यासास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन् न कारयन् न कृत्वं न कर्माणि लोकस्य सृजते प्रभु न कर्म फल संयोगम स्वभावातु वर्तते न धाते कस्य तत्पापं न चैव सुकृतिं विभु अज्ञानेन वृतं ज्ञानं तेन मूयते तत्त्व ज्ञानेन तु तदज्ञानं येषां नाश्रितम् आत्मनः तेषामदित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धय तदात्मना तन्निष्ठा तत्परायणा गच्छन्ति अपुनरवृत्तिं ज्ञाननिर्धूतकल्मष विद्याविनय सम्पन्ने ब्रह्मणे गाविहस्तिनि सुनि चैव स्वपाके च पंडिता समदर्शिना इहैव ते जिता सर्गो येषां समये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मादिते स्थितः न प्रहर्षे प्रियं प्राप्य नो द्विजे प्राप्य च प्रियं ते बुद्धिः असम्मूढो ब्रह्मविद् ब्रह्मणे स्थितः बाह्यस्पर्श असक्तात्मा विन्दति आत्मनि यत् सुखं सा ब्रह्मा योगयुक्तात्मा सुखम् अक्षयम् अश्नुते ये ते सम्पश्यजा भोगा दुःखयोनाय एव ते अधियन्तावन्ता कौन्तेय नातेषु रमते बुधः शक्नोति हैव या सोढुं पक्षरीरविमुक्षणात् कामक्रोधोत् पवं वेगं सा युक्ता सा सुखी नरः योऽनन्त सुखोऽन्त अराम तथान्त ज्योति एव यः सा योगी ब्रह्मनिर्वाणं
ब्रह्मभूतो अधिगच्छति लभन्ते ब्रह्म निर्वाणं ऋषय कृष्ण कल्मष छिन्नद्वैधा यतात्मानः सर्वभूताहितारत कामक्रोधा विमुक्तानां यतीनां यथा चेतसाम् अवितो ब्रह्म निर्वाणं वर्तन्ते विदितात्मनं स्पर्शं कृत्वा बहिर्बाह्यामा चक्षुश्चैवान्तरे भ्रुः प्राणापानो समाकृत्वा नासाभ्यान्तराचारिणो यतेन्द्रिया मनोबुद्धिर्मुनिमोक्षपरायणा विगते च भयाक्रोधो या सदा मुक्त एव स भोक्ताराम यज्ञातपतापासं सर्वलोकामहेश्वरं शुद्धं सर्वभूतानां ज्ञानात्वा मां शान्तिं गच्छति। इति श्रीमहाभारते शतसहस्रं संहितायां त्रय्यशिक्षायां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। अथ षष्ठोऽध्याय श्रीभगवानुवाच अनाश्रिता कर्मफलं कार्यं कर्म करोति यः सा सन्न्यासी सा योगिष्ठ निरागी चाक्रिय यं सन्न्यासमिति प्राहुः योगं तं विधि पाण्डव न हि असंशयत् संकल्पो योगी भवति कश्चन अरुक्षो मुनि योगं कर्म कारणम् उच्यते योगारूढस्य तस्यैव समान कारणम् उच्यते यदा हि नेन्द्रियार्थेषु न कर्मेषु अनुसज्जते सर्वसंकल्प सन्यासी योगारूढा तदोच्यते। उद्धारेद आत्मनात्मानं नात्मानम् अवसादये आत्मैव हि आत्मनो बन्धुः आत्मैव रिपो आत्मनः बन्धुः आत्मात्मा तस्य येन आत्मैव आत्मनः जिता अनात्मान तु शत्रुत्वा वर्तेतामात्मैव शत्रुवत् जितात्मानः प्रशान्तस्य परमात्मा समाहृतः शीतोष्ण सुख दुखेषु। माताजी तथा पमानयो ज्ञान विज्ञान तृप्तात्मा कुतस्थो विजितेन्द्रिय युक्त इति उच्यते योगी समालोकस्तमा कंचन शून्यमित्रै उदासीन मध्यस्था द्वेष बन्धुषु सदुष्व अपि च पापेषु समबुद्धि विशिष्यते योगे युञ्जिता सता तम् आत्मानं रहसि स्थितः एकाकी यतः चित्तात्मा न्यासे अपरिग्रह शुचो देशे प्रतिष्ठाय स्थिरम् अशासमात्मनः नाति उच्चितं नाति नीचं चैलज्जना कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यथा चितेन्द्रिया कृता उपविश्य शनैः युञ्ज योगमात्मा विशुद्धये सामं कायशिरोग्रीवं धारयन्त्यचलं स्थिर सम्प्रेक्ष्य नासिकाग्रं स्वं दिशा चनावलोकयम् प्रशान्तात्मा विगताभिः ब्रह्मचारी व्रते स्थितः मानसंयम्य माचित्तो युक्तः शीतमत्परः युञ्जमेवं सदात्मानं योगे नियत मानस शान्तिं निर्वाण परामं मत्संस्थानमधिगच्छति नादि अश्नात् योगोऽस्ति न चैकण्ठम् अनश्नत
नाचति स्वप्नशीलस्य जागतो नैव चार्जुन विहारस्य युक्तचेतस्य कर्मसु युक्तस्वप्नवबोध तस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मनि एव वतिष्ठित निस्फल सर्वकाम्यो युक्त इति उच्यते तदा यथा दीपो निवासस्थो नेङ्गते सोपमा स्मृता योगिनो यथा चित्तस्य युञ्जतो योगमात्मनः यत्तु परमते चित्तं नियुद्धं योगसेवया यत् चैवात्मनम् आत्मानं पश्यन्नात्मनि तुष्यति सुखमतन्तिकं यत्तत् बुद्धिर्गह्यम् अतीन्द्रियं वेति यथा न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा च परं लब्धं मन्यते नाधिकं तथा यस्मिन् स्थो न दुःखेन गुरुणापि विचाल्यते तं विद्याय दुःखसंयोगा वियोगं योगसंज्ञितम् सा निश्चयेन योगत्वो योगा निर्वना चेतसा संकल्पा प्रभवन् कामस् त्यक्त्वा सर्वन् अशिष्यत मनस्सेवेन्द्रियागामं विनियम्य समान्तता शनै शनै उपरामेद बुद्धय धीति गृहीतय आत्मसंस्थामना कृत्वा न किञ्चिदपि चिन्तय यतो यत् निश्चलन्ति मनः चञ्चलमस्थिरं ततो ततो नियम्यैत आत्मनि एव वशं नये प्रसन्नता मनाशं हे एनं योगिनं सुखम् उत्तमम् उपैति शान्तराजसं ब्रह्मभूतं कल्मषं युञ्जनेवं सदात्मानं योगी विघातकल्मषा सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतास्तम आत्मानं सर्वभूतानि चात्मनि इक्षते योगयुक्तात्मा सर्वत्र समदर्शन यो मम पश्यति सर्वत्र सर्वं यो मयि पश्यति तस्याहं न प्रणाश्यामि च सा च मे न प्रणाश्यति सर्वभूतास्तं यो मम भजति एकत्वमश्यता सर्वथा वर्तमनो वापि सा योगी मयि वर्तते आत्मोपाम्येन सर्वत्र समं पश्येति योजना सुखं वा यदि वा दुःखं सा योगी परमो मत अर्जुनवाच यो मां योगत्वया प्रोक्ता सम्येन मधुसूदना एतस्याहं न पश्यामि चञ्चला स्थिरं चञ्चला हि मना कृष्ण प्रमति बलवदृढम् तस्याहं निग्रहं न मन्ये वायो इव शुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनोदुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय ज्ञानेन च गृह्यते असंयतात्मना योगो दुष्पापत् इति मे मतः वस्यात्मान तु यतात सक्षो वा अवाप्तम् उपायत अर्जुनवाच अयिता श्रद्धयोपेतु योगचलितमानसा अपर्याप्य योगसंसिद्धिं कं गतिं कृष्ण गच्छति विभागस्ता छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणापति एतन्मे संशयं कृष्ण चेतुम् अर्हसि अशेषत वदन्य संशयस्य चेता न हि उपाद्यते श्री भगवान पार्थ
स्वेह नानामुत्रा विनाश्या तस्य तस्य विद्यते नाहि कालेन कृत कश्चित् दुर्गतिं तत गच्छति प्राप्य पुनः कृतं लोकान् उत्सित्वा शाश्वत समा शुचिनां श्रीमतं गेहे योगाभ्यासतो अभिजयते अथवा योगिनमेव कुलभवति धीमतम् एताधि दुर्लभात्तारं लोके जन्म ईदृशं तत्र तं भूति संयोगं लभते पौर्वदेहिकं यथा ते च ततो भूया तं सिद्धो कुरु नन्दन पूर्वभासेन ते तेनैव हि ह्रियते हि अवास्योऽपि स माताजी जिज्ञासु अपि योगस्य शब्द ब्रह्म तिवर्तते प्रयत्नात् यतात्मानस्तु योगे संसुत किल्बिष अनेक जन्म संसिद्धि ततो यति परम गतिम् तपस्विभ्यो अधिको योगी ज्ञानीभ्यो अपि मतोऽधिक कर्मीभिः चाधिको योगी तस्माद् योगी भवार्जुन योगिनाम् अपि सर्वेषां मत गतेन नतः आत्मना श्रद्धावान् भजते यो मां सामे युक्तात्मनो मतः इति श्रीमहाभारते सतसहस्र संहितायां व्ययशिक्षायां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयम योगो नाम शास्त्रोऽध्याय। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा। हरे कृष्ण। स्वाति चेट्टी नो। हरे कृष्ण माताजी। हरे कृष्ण। अधः सप्तमोऽध्यायः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यदा ज्ञास्यसि तत् शृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यम् अवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये एततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा अपरेयं तस्त्वन्यं प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणि न्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तदा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्मविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजस्तास्तामसाश्च ये मत्त एवेति तन्विद्धिं नत्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैर्येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपदन्ते नराधमाः
माययापहृतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्तार्थी ज्ञानी च भरतर्षभा तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवैते ज्ञानी तात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं नियममास्ताय प्रकृत्या नियता स्वया यो यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्याचलां श्रद्धां तामेव विददाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवन्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि च अर्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे सपना माताजी सपना is there Hare Krishna Sapna is there she has not joined Hare Krishna Mataji. yes Hare Krishna Mataji Yeah, you can ask Vaishnavi to continue Mataji. I think Sapna didn't join. okay Vaishnavi where is Vaishnavi yeah she is already taking 10 11 12 Mataji will be okay 8 9 10 11 12 too much ho jayega na Yeah, let us start with the 8th chapter. okay Meanwhile, I'll try to contact her. yeah okay or you want me to do so I'll do the 8th one I think these people will do Mataji. okay Mataji. Okay yeah who's going to do 8th chapter Hare Krishna Vaishnavi She's Hare there. Krishna Mataji, shall I read? Neeraja Okay. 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 If she's interested, you can do it Mataji. yes okay Yeah. Hare go Krishna. ahead yes Neeraja Mataji please go ahead Okay, Mataji. Hare Krishna. Arjuna uvacha kim Can tad you be on brahma kimadya. Hare Krishna Mataji can you unmute your video Unmute me. if possible Okay, Mataji. yes okay.
हरे कृष्ण माताजी। हरे कृष्ण माताजी। किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अतिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कदं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कदं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्ग कर्म संहिता अधिभूतं क्षरो भाव पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतांवर अन्तकाले च मामेव स्मरन् मुक्त्या कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिं मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयान् कविं पुराणमनुशासितारम् अनोरणीयां स मनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमवुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यत्ययो वीतरागः यदिष्टं तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनो हृदि निरुध्य च मोज्ञादायात्मनः प्राणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम शाश्वतं नाम्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मा भुवनालोकात् पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् आहर्यद् ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते होरात्रविदो जना अव्यक्त्याद्यव्यक्त्यायः अव्यक्त्याद्व्यक्त्ययः सर्वा प्रभवन्त्यहरागमे रात्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परपार्थ भक्त्या लभ्यस्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयता यान्ति तं कालं वक्ष्यामि भरतर्षभः अग्निर्ज्योतिरः शुक्ल षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म विदो जना धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योति योगी प्राप्य निवर्तते शुक्लकृष्णे गति ह्येते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पादजानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु त्वा योगी परं स्थानमुपैति चाद्यम् इति महाभारते शतसहस्र्यां संहितायां व्ययासिक्यां समापर्वाणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्मयोगो नामोऽष्टमोऽध्यायः।
हरि हरे Hare Krishna, कृष्णा Hare हरे कृष्णा Krishna, कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्ण माता जी। Hare Krishna. Who's going to take up ninth? You want to take Neeraja Mataji? 9? ओके माता जी। Yes. श्री भगवान उवाच Put on your इदं video. तु ते Put on your video and get started. श्री भगवान उवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यानुसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधाना पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं ते त्वेषावस्थितः न च मत्सानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थो मामात्मा भूतभावनः। यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तदा सर्वाणि भूतानि मत्सानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात्। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं। मोघाशामोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यज्ञं तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहं क्रतुरहं यज्ञस्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतं। पिताहमस्य जगतो माता दाता पितामहा वेद्यं पवित्रमोङ्कार रुक्साम यजुरेव च। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयः स्थानं निधानं बीजमव्ययम्। तपाम्यहमहं वर्षं निगृह्णोमुत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। त्रैविध्यमां सोमपापूतपापा यज्ञैर्विष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान्। ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति। एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते। अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विता तेऽपि मामेव कौन्तेय यजन्त्या विधिपूर्वकम्। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामविजानन्ति तत्त्वेनातश्च्यवन्ति ते। यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम्। पत्रं पुष्पं फलं तोयं ये मे भक्त्या प्रयश्यति तदहं भक्त्युपरहृतम् अश्नामि प्रयतात्मनः। यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम्। शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धने संन्यासयोगयुक्तात्मा विमुक्तो मामुपश्यसि। समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम्। अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव स मन्तव्यः सम्यग् व्यवसितो हि सः। क्षिप्रं भवति धर्मात्मा शश्वश्चान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति। मां हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रा तेऽपि यान्ति परां गतिम्। किं पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयस्तदा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व माम्।
मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसे युक्तैवम् आत्मानं मत्परायणः। इति श्री महाभारते शतसहस्रयां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोग नाम नवमोऽध्यायः। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। Hare Krishna. हरे कृष्ण माताजी। Yes, Hare Krishna. Vaishnavi, are you ready? Yes, Mataji. Yes. अतः दशमोऽध्यायः श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया नामे विधुसुरगणा प्रवभं न महर्षया अहमादिर्हि देवानां महर्षिणां च सर्वशः यो मामजमनादिं च वेत्ति लोकामहेश्वरा असम्मूढसमर्थ्येषु माताजी can you scroll? सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं दमा समा सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिस्तपोदानं यशो यशा भवन्ति भावभूतानां मत्ता एव पृथग्विधा महर्षाय सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोकाय मा प्रजा एतां विभूतिं योगं च मम यो वेति तत्त्वतः सोऽविकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्ता सर्वं प्रवर्तते इति मत्वा भजन्ते मां गूढं भावा समन्विता मच्चिता मद्गता प्राणा बोधयन्ता परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतं प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकाम्पार्थं नहमज्ञानजं तमा भावस्तो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यं नादिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा अथितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्रुतं मन्ये यन्मां वादसि केशव नाहि ते भगवान् व्यक्तिं विदुर्देवा न दानवा स्वयं एवात्मनात्मानं माताजी वेत्तात्वं पुरुषोत्तमा भूतभावनभूतेशा देवदेवा जगत्पते वक्तुमर्हसि अशेषेण दिव्या ह्यात्मा विभूतया या विभूतिभिर्लोकान् इमां त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिं त्वां सदा परिचिन्तयान् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विष्टरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्ता ते कथयिष्यामि दिव्या ह्यात्मा विभूतया प्रधान्यथा कुरु श्रेष्ठा नास्त्यन्तो विष्टरस्य मे अहमात्मा गुडाकेश भूताश्चया स्थिता अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानमहं विष्णुर्ज्योतिषां रविरंशुमान् मारीचिर्मरुतामस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवा इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षराक्षसां वासुनां पावकश्चास्मि मेरुशिखरिणामहं पुरुषाशां च मुख्यं मां विद्धि पार्थ बृहस्पतिं
सेनानीनामहं स्खण्डा सरसामस्मि सागरा महर्षिणां भृगुरहं गिरामाश्मेकम् अक्षरम् यज्ञानं जपयज्ञोऽस्मि स्थावराणां हिमालया अश्वत्था सर्ववृक्षाणां देवर्षीणां च नारदा गन्धर्वाणां चित्रराता सिद्धानां कपिलो मुनि उच्चैश्रवसमाश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नाराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्धर्पा सर्पाणाम् अस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो यादसामहम् पितॄणाम् आर्यमा चास्मि यमा संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालाकालायतमहम् मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवतामस्मि रमाशस्त्रावृथामहम् झसानां मकरश्चास्मि श्रोतसामस्मि जानवी सर्गाणामाविरक्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्यानां वादा प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वासामाशिकस्य च अहमेवाक्षयकालो धातहं विश्वतो मुखा मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्ति श्रीर्वाक् च नारीणां स्मृतिर्मेधा धृति क्षमा बृहत्सामा तथा साम्नां गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरा द्युतं चलयतामस्मि तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्वावतामहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जया मुनीनामाप्यहं व्यासा कवीनामुशना कवि दन्तो दमयताम् अस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं नावतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्स्यान् मया भूतं चराचरम् नातोऽस्ति मम दिव्यानां विभूतीनां परन्तप एषा तुद्देशता प्रोक्तो विभूतेर्विष्टरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमादूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंस सम्भवम् अथा वा बहुनैतेन किं न तेन तवार्जुन विस्तभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम दशमोऽध्यायः। हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। अतः एकादशोऽध्यायः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसन्नितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरसो मया त्वत्ता कमलपत्राक्ष महत्म्यम् अपि चाव्ययम् एवमेतद्यथात् तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपं नैश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभु योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्यामि पार्थरूपाणि शतशोऽथ सहस्रशा नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मारुतस्तथा बहून्यदृष्टपूर्वाणि पश्यश्चार्याणि भारत
इहैकस्तं जगत्कृत्स्नं पश्याद्या सचराचरं मम देहे गुदाकेश यच्छान्या द्रष्टुमिच्छसि नातु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि चक्षुर्पश्यामि योगमैश्वरं सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकावक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकादिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वश्चार्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भाषादृशी स्यात् भाषस्तस्या महात्मना तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तम् अनेकदा अपश्यद्देव देवस्य शरीरे पाण्डवस्तथा तथा सा विस्मयाविष्टो हृष्टरोमा धनञ्जया प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्मानमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यम् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं च माद्यं न पुनस्तवाधिं पश्यामि विश्वेश्वर विश्वरूपम् किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्यया शाश्वता धर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनाधिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिशूर्यनेत्रं पश्यामि त्वां दीप्तहुतासवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यतीतं महात्मान् अमीहि त्वां सूरसङ्गा विशान्ति केचित् भीता प्राञ्जलायो गृह्णन्ति स्वस्तीति उक्त्वा महर्षि सिद्धसङ्गा स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वेश्विनौ मारुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बाहूदरं बाहुदंष्ट्राकरालां दृष्ट्वा लोका प्रव्यतीतस्तथाहं नभास्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीपविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि समं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभेश शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धार्तराष्ट्रस्य पुत्रा सर्वे सहैवावनिपालसङ्घै भीष्मो द्रोणासूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यै वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्घै यथा नदीनां बहवोपवेगा समुद्रमेवाभिमुखा द्रवन्ति तथा तवानि नरलोकवीरा
विशन्ति वक्त्राणि अभिविज्ज्वालयन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोकास्तवापि वक्त्राणि समृद्धवेगा लेलिह्यासे ग्रसमाना समन्ता लोकान् समग्रान् वदनज्वलाद्भिः तेजोभिरापूर्य जगत् समग्रम् भाषस्तभोग्रा प्रतपन्ति विष्णो अक्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववरा प्रसीदा विज्ञातुमिच्छामि भवन्तमाद्यं नहि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकाक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्ता ऋतेऽपि त्वां न भविष्यन्ति सर्वे येव स्थिता प्रत्यनीकेषु योधा तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहता पूर्वमेवं निमित्तमात्रं भव सद्य साक्षिन् द्रोणं च भीष्मं च जयाद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठा युध्यस्व जेतासि रणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमाना किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीता प्रणम्य अर्जुन उवाच माताजी can you scroll down? स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्याति अनुराज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घा कस्माच्च तेन न मेरन्महात्मान् गरीयसे ब्राह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवासा त्वमक्षरं सारसत्तत्परं यत् त्वमादिदेवा पुरुषा पुराणस्त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुणा शशाङ्खा प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृथा तटस्थे नमोऽस्तु ते सर्वथा एव सर्वा अनन्तवीर्यामित विक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वा सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्छावहासार्थमसत्कृतो विहारशय्यासनभोजनेषु एकोऽस्थवाप्यच्युता तत्समक्षं तत्क्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्ति अभ्यधिका कुतोऽन्यो लोकत्रयेऽप्यप्रतिमा प्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वं महमीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रिया प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन चाप्रव्यतीतं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनागादिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव
तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्ट्वा पूर्वम्। न वेदयज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपा सख्यहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा। माथे व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृन्ममेदं व्यपेतभिः प्रीतमना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्ता न सचेता प्रकृतिं गता। श्रीभगवानुवाच सुदर्शनमिदं रूपं दृष्ट्वा नासि यन्मम देवा आप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणा। नाहं वेदैर्न तपसा न दानेन न चेज्यया सत्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया सख्याहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। मत्कर्मा कृन्मत्परमो मद्भक्ता सङ्गवर्जिता निर्वैरा सर्वभूतेषु यसमामेति पाण्डवा। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। अतः द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ता तमामतः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्रागम् अचिन्त्यं च कूटस्थं अचलं ध्रुवम् सन्नियम्येन्द्रियाग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूताहिते रतः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवाप्तिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येनैव योगेन मां ध्यायन्ता उपासते तेषामहं समुद्धर्ता मृत्यु संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येवामनाधत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव तौर्ध्वं न संशया अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासायोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्मा परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतएतदप्यसक्तोऽसि कर्तुं मद्योगमाश्रिता सर्वकर्मफलत्यागं तथा कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रा करुण एव च
निर्ममो निरहङ्कारा समधुक्ता सुखाक्षमी सन्तुष्टा सततं योगी यतात्मा दृढनिश्चया मय्यर्पितमनो बुद्धिर्यो मद्भक्ता समे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च या हर्षमर्षाभयोद्वेगैर्मुक्तो यात् स च मे प्रिया अनपेक्षा शुचिर्दक्षा उदासीनो गताव्यथः सर्वारम्भा परित्यागी यो मद्भक्ता समे प्रिया यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभा परित्यागी भक्तिमान्या समे प्रिया समाशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णा सुखदुःखेषु समासङ्गा विवर्जिता तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेता स्थिरा मतिर् भक्तिमान् मे प्रियो नरा ये तु धर्मामृतम् इदं यतोक्तं पर्युपासते श्रद्धानामत्परमा भक्तास्तेतीव मे प्रिया ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः। हरे कृष्णा कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण माताजी। हरे कृष्ण। अथ त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञ विभागयोगः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद् वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यपि दीयते एतत् यो वेदितं प्राहुः क्षेत्रज्ञ इति तत्विता। क्षेत्रज्ञं चापि मां वित्ति सर्ववेदेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यात्र च यद्विकारी यतश्च यत् स च यो यत्प्रकोपश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं सन्तोऽपि विविधैः पृथक् ब्रह्मसूत्रैर्बतैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरा इच्छा द्वेष सुखं दुःखं सङ्घातश्चेतना कृति एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्। अमानित्वं मतं पित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रह इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुवर्तनम् असक्तिरनभिष्वङ्ग पुत्रधार गृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वं हरतिर्जनसंसति अध्यात्मज्ञाननित्यत्वं तत्तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यत्ततोऽन्यथाम्। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतम् आश्नुते अनादिमत्परं ब्रह्म न सद्धन् न सदुच्यते सर्वतः पाणिपादं तत् सर्वतोषि शिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणपासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तत् अविज्ञेयं दूरस्थं शान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं बोधपर्तृ स तज्ज्ञेयं कृषिष्णु प्रभविष्णु च जयतीशाम् अपि तज्ज्योतिष्ठमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानकर्कम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद् विज्ञाय मद्भावा
योपपद्यते प्रकृतिं पुरुषं चैव विद्यनाति भावभिः विकारंश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषो सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि पुङ्गते प्रकृतिज्ञानगुणान् कारणं गुणसङ्कोऽस्य सत्तसत्योनिजन्मसु उपद्रष्टानुमन्ता च कर्ता भोक्ता महेश्वर परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह स्वधा सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मा हि पश्यन्ति केचिदात्मनः योगेन कर्मयोगेन चापि अन्व एवमनन्तवान्येभ्य उपासिरन्त्येव मृत्युं श्रुतिपरायणा यावत् सञ्जायते किञ्चित् सत्त्वं वरदजङ्गमं क्षेत्रक्षेत्रज्ञ संयोगात् तद्वित्ति परदर्शभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व अविनश्यन्तं यः पश्यति स पश्यति समपश्यन्नि सर्वत्र समवस्थितम् ईश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूत पृथक्भावम् एकस्थम् अनुपश्यति तत एव च विस्तारं ब्रह्म सम्भत्यथो यथा अनादित्वा निर्गुणत्वात् परमात्मा अव्यय शरीर कौन्तेय न क्रोधी न लिप्यते यदा सर्वगतं सौक्ष्म्याद् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तदात्मानोपलिप्यते यदा प्रकाशयत्येक कृत्स्नं लोकम् इमं रवि क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा बुद्धप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रक्षेत्रज्ञ विभागयोगो नाम त्रयोदशोऽध्यायः हरे कृष्ण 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 हरे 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 राम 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 हरे हरे अथ चतुर्दशोऽध्यायः गुणत्रय विभागयोगः श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं ज्ञात्वा मुनयः सर्वे परां सिद्धिम् इतो गता इदं ज्ञानमुपाश्रित्य मम साधर्म्यम् सर्गे पीनोपजायन्ते प्रलये न विदन्ति च मम यो निर्वहद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भव सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति तासां ब्रह्म महत्योनिरहं बीजप्रदाता सत्वं रजस्तम इति गुणा प्रकृति संभवा निबध्नाति महाबाहो देहे देहिनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकनमव्ययम् शोकसंख्येन पत्नादि ज्ञानसंख्येन चानक रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसंख्येन देहिनं तमस्त्वज्ञेन जम्बिति मोहनं सर्वदेहिनं प्रमादाय नित्याभिस्तन्निबध्नाति भारत सत्वं शोके सञ्चयति रजकर्मणि ज्ञानमावृत्य दूधमां प्रमादे सञ्चयते युधा रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमसत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाशः उपजायते ज्ञानं यथा तथा विद्याद् विवृत्तं सत्तं यथा लोभ प्रवृत्तिरारंभ कर्मणामाशमस्पृहा रजस्येतानि जायन्ते विवृत्ते परदर्शभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृत्ते गुरुनन्दन यथा सत्त्व प्रवृत्ते धूप प्रलयं यादि देहभृत् ततोत्मावितां लोकान् अमलान् प्रदीप्यते रजसि प्रलयं गत्वा कर्मसङ्ख्येषु जायते तथा प्रलयनस्तमसि मूढयोनिषु जायते कर्म न सुकृतस्यागो सात्विकं निर्मलं बलं रजसस्तु बलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जयते ज्ञानं रजसो लोभ एव च प्रमाद मोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसा जगन्यगुणवृत्तिस्ता अधो गच्छन्ति तामसा ज्ञानं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति गुणानेतानि त्रीणान् देहि समुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमाश्नुते अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किम् आचार्य गतं चैतां स्त्रीन् गुणान् वीत्यते श्रीभगवान् उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डवानात्तवेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षिते उदासीना गुणैर्यो न विशाल्यते गुणा वर्तन्त इत्येवं योपतिष्ठन्ति निङ्गते समदुःख सुखस्वस्थ समलोष्टाश्मकाञ्चन तुल्य प्रिया प्रियो धीरस्तुल्य निन्दात्मा
स्तुति मानापमानयोः स्तुल्यो मित्रारि पक्षयो सर्वारम्भ परित्यागी गुणातीत स उच्यते। मां च यो व्यभिचार भक्तियोगेन सेवते स गुणान् समधीत्य तान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य कान्तिकस्य च। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभागयोगो नाम 14 अध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। अथ 15 अध्यायः पुरुषोत्तम योगः। श्री भगवानुवाच ऊर्ध्वमूलमदशाकमश्वत्थाम अश्वत्थं प्राहुरव्ययं सन्तंसि यस्य पर्णानि यस्तं वेद स वेत्तवेत्। अतश्चोर्ध्वं परश्रुतास्तस्य शाखा गुणा प्रवृत्ता विषय प्रबाला अतश्च मूलान्यनुसन्तनाति कर्मानुबन्धीनि मनुष्यलोके न रूपम् अस्येह तथापलप्यते नान्तो न साधिर्न च सम्प्रतिष्ठा। अश्वत्थम् एनं सुहृदमूलम् असङ्घ्ये शस्त्रेण दृढेन चित्वा ततः पतं तत् प्रेमाकित्वं यस्मिन् कथा न निबध्नाति भूय तमेव चात्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसुधा पराणि निर्माणमोहाजितसङ्कदोष अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःख स्मैर्गच्छन्त यमूढा पदम् अव्यं तत् न तत्पासयते सूर्यो न शशाङ्को न पावका यत्कत्वा न निवर्तन्ते तत्ताम परब्रह्म ममैवांशो जीवलोके जीवभूत सनातन मनःषष्ठानीतर्याणि प्रकृतिस्थानि कर्षति शरीरं यतवाप्नोति यच्चाप्युक्तामतीश्वर गृहीत्वैतानि संयाति वायुर्कन्तानि भाष्यथ श्रोतं चक्षुस्पर्शानं रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेव्यते उत्क्रामन्तं स्थितं भावि पुज्ञानं वा गुणान्विदं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषु यदन्तो योगिनश्चैनं पश्यन्त आत्मान्यवस्थितं यन्तो क्रोधात्मनो नैनं पश्यन्त यचेतसा तादिकं तेज जगत्पास्ते किलं यच्छन्ति छाक्तो तत्तेजो वित्ति मामकम् कामाविश्य च भूतानि तारयाम्यहं ओजसा पुष्णामि शौचदीत् सर्वा सोमा भूत्वा रसात्मक अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रित प्राणापान समायुक्त पसाम्यन्नं चतुर्विधं सर्वस्य चाहं श्रुतिसन्निविष्टा मत्त संस्मृतिर्ज्ञानम् अबोहनं च वेदैश्च सर्वैरहम् एव वेद्यो वेदान्तकृत वेदवित् एव चाहम् द्वाविमौ पुरुषौ लोके शरश्चाक्षर एव च शर सर्वाणि भूतानि गूढस्थो शर उच्यते उत्तम पुरुषस्त्वन्य परमात्मोत् यथा हृदय योगलोकत्रयम् आविश्य विप्रत्यव्य ईश्वर यस्माक्षरमतीतोऽहम् अक्षरात् अभिचोत्तम अदोऽस्मि लोकद्वेते च प्रतीत पुरुषोत्तम यो मामेवमसम्मूढा जानाति पुरुषोत्तमं स सर्वविद् भजन्ति मां सर्वभावेन भारत इति गुह्यतं शास्त्रम् इदम् उक्तं मया नक इतद्भूत्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम 15 अध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। Shruti, the 16th chapter. Yes, please take up, ma'am. ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ षोडशोऽध्यायः। श्री भगवानुवाच अभयं सत्त्व संशुद्धिर्ज्ञान योग व्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलं तेजक्षमा धृतिः शौचम् अद्रोहो नातिमानिता
भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानेन च अभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद् विमुक्षाय निबन्धायासुरी मता माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशप्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान् विदुरासुराः न शौचन्नापि चाचारो न सत्यं तेषु विद्यते असत्यं प्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहेतुकम् एतान् दृष्टिमवष्टभ्य नष्टात्मानोत्मबुद्धयः प्रवन्त्यग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित दुष्पूरं दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तां परिमेयाञ्च प्रेरयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धः कामक्रोधपरायणः इहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्ति दमपि मे भविष्यति पुनः धनम् असौ मया हतश्चतुर् हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कोऽन्योऽस्मि सदृशो मया यक्षे दास्यामि बोधिष्य इत्यज्ञान विमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्परदेहेषु तद्विषन्तोऽभ्यसूयकाः तानहं दिशतः क्रूरान् संसारेषु नराधमान् क्षिप्राम्यजस्रमशुभान् आसुरेष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्य कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्य द्वारनाशनमात्मनः काम क्रोध तथा लोभस्तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारे स्त्रिभिर्नरः आचार्यात्यमनश्रेयस्ततो यान्ति परां गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। यस हरे कृष्ण माताजी। हरे कृष्ण बसंती यस माताजी। ओम श्री परमात्मने नमः। अथ सप्तादशोऽध्यायः श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्राविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्री भगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः अशास्त्राविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागाबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुः सत्त्वबलारोग्यं सुखप्रीतिविवर्धनाः रस्याः स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः कट्वं मालवनात्युष्ण तीक्ष्णरूक्षा विदाहिनः आहारा राजसस्येष्ट दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टामपि चामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यामेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्बार्धामपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विधिहीनामसृष्टान्नं
मन्त्रहीनामदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्रज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यामहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मा विनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिहा प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं दातव्यामिति यद्दानं दीयते सुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं। यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम्। अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम्। ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्रह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानातपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यानभिसन्धाय फलं यज्ञातपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च तदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा तच्छब्दः पादयुज्यते यज्ञे तपसि दाने च स्थितिः सदत्ति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धयाहुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रयविभागयोग नाम सप्तादशोऽध्यायः। हरे कृष्णा कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। ओम श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषीकेश पृथक्केशी निषूदन। श्रीभगवान् उवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्माफलत्यागं प्राहुस्त्यागं विचक्षणाः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानातपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानातपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः सुप्तमित्येव यत्कर्म कायक्लेशाभयात् त्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्या कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहाभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्याभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानां तदा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमं शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्ताराम् आत्मानां केवलं तु यः पश्यत्याकृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिरस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते
ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदन करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिविधैव गुणभेदतः रोचते गुणसंख्याने यथा वत्सृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं हि भक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावं पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृष्णावदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्धवदल्पं च तत्तामासमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासां तदा तद्राजासमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्षा च पौरुषं मोहादारभ्यते कर्म यत्तत् तामसमुच्यते मुक्तसङ्गो न हंवादी कृत्युत्साह समन्वितः सिद्ध्यसिद्ध्योर्निर्विराकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतः स्तब्धः शठो नैष्कृतिकोलसः विषाददीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदनृतेश्चैव गुणतास्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अधया अयधावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतां च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च अविमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तां च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्तं तत्तामासमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मण क्षत्रिय वीशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावा प्रभवैर्गुणैः शमो दमस्तपः शौचं क्षान्तिराजवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्मा स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिगौरक्ष वाणिज्यं वैश्यकर्मा स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरितः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धिं यथा विन्दति तत् शृणु यतः प्रवृत्तिर्भूतानां येन सर्वामिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् प्रधर्मो विगुणः परधर्मात्मनुष्ठितात् स्वभावनियतं कर्म कुर्वान्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत सर्वारम्भा हि दोषेण धूमेनाग्निरावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यदा ब्रह्मा तदाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानां नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ व्युदस्य च विविक्तसेवी लघ्वासे यत वाक्कायमानसः ध्यानयोगापरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्यते निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां ततो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्वपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगामुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारात् न शोष्यसि न विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्यः इति मन्यसे मिथ्यैषा व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति
स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्यावशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यातरं मया विमुष्ट्रयुक्तादशेषेण यथेच्छसि तथा कुरु सर्वगुह्यातमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इतं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाचं न च मां योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैशत्य संशयः न च तस्मान् मनुष्येषु कश्चिन् मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते च य इमं धर्म्यं संवादामावयोः ज्ञानयज्ञेन तेनाहम् इष्टः स्यामिति मे मतिः श्रद्धवाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतत् श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा तत्प्रसादान्मद्याच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमं श्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतगुह्यामहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्मृत्य संवादम् इमम् अद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजान् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीद्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। हरे कृष्णा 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 हरे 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 राम हरे राम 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 हरे हरे। Thank you all for Hare Krishna. Hare Krishna Mataji. Hare Krishna Mata. You can conclude, Mataji. Yes. Hare Krishna. I'll just stop the recording.